others. पञ्चविंशोऽध्यायः सर्पदंश से रोहित के मृत्यु तथा रानी का करुण विलाप होना पहरेदारों का रानी को राक्षसी समझकर चांडाल को सौंपना तथा चांडाल का राजा श्री हरिश्चंद्र को उसके वध की आज्ञा देना। श्री सूत उवाच एकदा तु गतोरन्तुम् बालके सहितो पहे वाराणस्य नाति दूरे रोहिताख्या कुमारकः क्रीडां कृत्वा ततो दर्भान् नयेतुम् उपचक्रमे कोमलानल्पमूलाश्च समग्रासक्तनुसारतः आरपीत्यर्थम् इत्युक्त्वा हस्तयुग्मेन यत्नतः संलक्षणास्य समिधो बहिरित्वं सलक्षणम् पलास काष्ठान्याताय विनिघ्नाहुमार्तमातरात् मस्तके भारतम् कृत्वा खिद्यमान पदे पदे उदकस्थानमासाद्य तदा बालात्रिसन्दितः भुविभारम् विनिक्षिप्य जलस्थाने तदा शिशु कामता सलिलम् पीत्वा विश्रम्याच मुहूर्तकम् वल्मीकोपनिविन्यस्त भारो हर्तुम् प्रसक्तमे विश्वामित्राजया तावत् कृष्णसर्पो भयावह महाविशो महाघोरो वल्मीका निर्गत तदा तेनासो बालको दष्टः तदेव चापपातः रोहिताख्यमृतम् दृष्ट्वा ययुर्बालाद्विद्यालयम् त्वरितो वयसं विघ्ना प्रोचुतन्मातुरग्रतः हे विप्रदासिते पुत्र क्रीडां कर्तुम् बहिर्गता अस्माभिः सहिता तत्र सर्पदष्टो मृतस्तता इति सा तद्वचः श्रुत्वा वज्रपातोपमम् तदा पपातमूर्छिता भूमो छिन्ने वा कदली यथा अततां ब्राह्मणो रुष्टः पानीयेनाभिषिञ्चतः मूर्ता चेतना प्राप्ता ब्राह्मणस्तामथा ब्रवीत् श्रीब्राह्मण उवाच अलक्ष्मीकारकम् निन्द्यम् जानति त्वम् निशामुखे रोदनम् कुरुते दुष्टे लज्जाते हृदयेन किम् ब्राह्मणेनेव मुक्ता स न किञ्चित् वाक्यमब्रवीत् रुरोदकरुणाम् दीना पुत्रशोकेन पीडिता अश्रुपूर्णमुखी दीना दूसरा मुक्तमूर्धजा अथ ताम् कुपितो विप्रो राजा पत्नीमभाषत दिक्त्वाम् दुष्टे क्रयम् गृह्या मम काया विलुम्पसे असक्ता चेत् कथम् तर्हि गृहीतम् मम सद्धनम् एवम् निर्वर्तिता तेन क्रूरवाक्ये पुनः पुनः रुदिता कारणम् प्राह विप्रम् गद्गदया गिरा स्वामिन् मम सुतो बालः सर्पदष्टो मृतो महे अनुज्ञा मे प्रयच्छस्व द्रष्टुम् यास्यामि बालकम् दुर्लभम् दर्शनम् तेन सञ्जातम् मम सुव्रता इत्युक्त्वा करुणम् बाला पुनरेव रुदोदः पुनस्ताम् कुपितो विप्रो राजपत्नीमभाषतः श्रीब्राह्मण उवाच षठे दुष्टसमाचारे किम् न जानासि पातकम् य स्वामी वेतनम् गृह्य तस्य कार्यम् विलुम्पते नरके पच्यते शोथ महारौरवपूर्वके उषित्वा नरके कल्पम् ततोऽसौ कुट्कुटो भवेत् किमनेनाथ वा कार्यम् धर्म संकीर्तनेन मे यस्तु पापरतो मूर्खा क्रूरो नीचो निता सठ तद्वाक्यम् निष्फलम् तस्मिन् भवेदाबीजमिवोसरे एहि ते विद्यते किञ्चित् परलोकभयम् यदि एवमुक्त्वा तसा विप्रम् वेपमाना ब्रवीद्वचः कारुण्यम् कुरु मे नाथ प्रसीदासु मुखो भव
प्रस्थापय मुहूर्तं मां यावद्रक्षामि बालकं एवमुक्त्वा तसा मूढ्ना निपत्या द्विजपादयो रुरोध करुणं बाला पुत्रशोकेन पीडिता अतः कुपितो विप्रा क्रोधसंलग्नलोचनः श्रीविप्र उवाच किं ते पुत्रेण मे कार्यं गृहकर्म कुरुष्व मे किं न जानासि मे क्रोधं तथा घातकफलप्रदम् एवमुक्त्वा सीता धैर्यात् गृहकर्म चकारः अर्धरात्रौ गतः तस्य वादाव्यङ्गादिकर्मणा ब्राह्मणे नाथ सा प्रोक्ता पुत्रपार्श्वव्रताधुना तस्य दाहादिकं कृत्वा पुनरागच्छ सत्वरम् न लुप्येत यथा प्रात गृहकर्मं ममेति च ततस्ते काकिनी रात्रौ विलपन्ते जगामः दृष्ट्वा मृतं निजं पुत्रम् मृषं शोकेन पीडिता यूथभ्रष्टा कुरङ्गीव विवत्सा सौरवे यथा वाराणस्या बहिर्गत्वा क्षणा दृष्ट्वा निजं सुतं शयानं रङ्कवद्भूमो काष्ठदर्भात्मिनोपरि विललापाति दुःखात शब्दं कृत्वा सुनिष्ठुरम् एहि मे सम्मुखं कस्मात् रोषितोऽसि वदाधुना आयस्याभिमुखो नित्यम् अम्बेत्युक्त्वा पुनः पुनः गत्वा स्वस्पदा तस्य पपातोपरि मूर्च्छिता पुनः सा चेतनां प्राप्य दुर्गम् आलिङ्ग्य बालकम् तन्मुखे वदनं न्यस्य दुरोतात स्वने तदा कराभ्यां ताडनं चक्रे मस्तकस्योदरस्य च हा बालहासितो वत्स हा कुमारक सुन्दर हा राजन् कगतोऽसि त्वं पश्येयं बालकं निजं प्राणेभ्योऽपि गरीयासं भूतले पतितं मृतं तथा पश्यन्मुखं तस्य भूयो जीवितशङ्कया निर्जीववदनं ज्ञात्वा मूर्छितानि पपातः हस्तेन वदनं गृह्य पुनरेवमभाषत शयनं त्यज हे बाल शीघ्रं जागृहभीषणं निषाधं वर्धते चेदं शिवासत निनादितं भूतप्रेतपिशाचादि डाकिनीयूतनादितं मित्राणि ते गतान्यस्ता त्वमेकस्तु कुतस्थिता मित्राणि ते गतान्यस्ता त्वमेकस्तु कुतस्थिता श्रीसूत उवाच एवमुक्त्वा पुनः तन्मे करुणं प्ररोदः आशिषो बालः वत्स रोहिताख्या कुमारका त्रिपुत्र प्रतिशब्दं मे तस्मात्त्वं न प्रयच्छसि तवाहं जननी वत्स किं न जानासि पश्य मां ते सत्यागता जनासात् पुत्रभर्ता स्वविक्रयात् यदासि त्वा च जीवामि त्वां दृष्ट्वा पुत्र केवलं ते जन्म समये विप्रे राधिष्ठं यत्त्वनागतं दीर्घायो पृथिवी राजा पुत्र पुत्र समन्वितः सूर्यदान रति सत्त्वो गुरुदेव द्विजाचकः माता पित्रोऽस्तु प्रिया कृत् सत्यवादे जितेन्द्रियः इत्यादि सकलं जातम् असत्यम् अधुना सुता चक्रमच्चावातपत्र श्रीवत्स स्वस्तिका ध्वजा तव पाणितले पुत्र कलशश्चामरं तथा लक्षणानि तथान्यानि त्वदस्ते यानि सन्ति च तानि सर्वाणि मोघानि सञ्जातान्याधुना सुता हा राजन् पृथिवीनाथ क्वते राजं कमन्त्रिणः क्वते सिंहासनं तत्रं क्वते खड्गाकतत्तनं क्व सायोध्या क्व हर्म्याणि क्व गजास्वरथ प्रजा सर्वमेतत्तथा पुत्र मां त्यक्त्वा क गतोऽसिरे आकान्तहानिपागच्छ पश्येमं सुतं प्रियं
येन ते रिङ्गतावक्ष कुङ्कुमेनावलेपितम् स्वशरीररजापङ्के विशालम् मलिनीकृतम् येन ते बालभावेन मृगनावे विलेपितः प्रंसितो बालतिलक तवाङ्कस्थेन भूपते यस्य वक्त्रम् मृदा लिप्तम् स्नेहाद्वे चुम्बितम् मया तन्मुखम् मल्लिकालिङ्गम् पश्ये कीटे विदूषितम् आराजन् पश्यतम् पुत्रम् भुविष्टम् रङ्कवन्मृतम् हा देव किम् मया कृत्यम् कृतम् पूर्वभवान्तरे तस्य कर्म परस्येह न परामुपलक्ष्ये हा पुत्रः सितो वत्स हा कुमारकसुन्दरा एवम् तस्याभिलापम् ते श्रुत्वा नगरपालका जागृता त्वरिता तस्य पार्श्वमीयो सुविस्मिता सृजना उवाच का त्वम् बालस्य कस्यायम् पतिस्ते कुत्र तिष्ठिते एकेव निर्भया रात्रो कस्मात् किमिह रोदिषे एवमुक्त्वा तसा तन्वे न किञ्चित् वाक्यमब्रवीत् भूयोऽपि पृष्टा सा तूष्णीम् स्तब्धिम् भूता बभूवः विरलापात्य दुःखार्ता शोकाश्रुरुक्तलोचना अत ते सङ्किता तस्याम् रोमाञ्चिततनुरुहा सन्तस्ता प्राहुरन्योन्यम् उद्धृतायुधपाणयः नूनम् स्त्री न भवेत् तेषा यथ किञ्चन्न भासते तस्माद्वत्या भवेद्देषा यत्नतो बालघातिने शुभाते तर्हि किम् यत्र निसर्दे तिष्ठते वै वक्ष्यात् मनया नूनम् आनीता कस्यचित् शिशो इति उक्त्वा ते गृहीता सा गाढम् केशेषु सत्वरम् भुजयोरपरैश्चैव केश्चापि गलके तथा खेचनीयासतीत्युक्तम् बहुवी शास्त्रपाणिवे आकृष्टा पत्रणे नीता चाण्डालाय समर्पिता हे चाण्डाल बहिः दृष्टा यस्नाभिः बालघातिनी वद्यताम् वद्यतामेषा शीघ्र नीत्वा बहिःस्थले चाण्डाला प्राताम् दृष्ट्वा ज्ञातेयम् लोकविश्रुता न दृष्टपूर्वा केनापि लोकडिम्बान्यनेकदा पश्चितान्यनया भूरि भवद्वे पुण्यमर्जितम् ख्यातिवासश्रते लोके गच्छतम् च यथा सुखम् द्विजस्त्री बालगो घाते स्वर्णतेयी च यो नरः अग्निदो वर्तमाघाते तमद्यपो गुरुतल्पतः महाजन विरोधी च तस्य पुण्यप्रदोवध द्विजस्यापि स्त्रियो वापि न दोषो विद्यते वधे अस्यावधश्च मे योग्या इत्युक्त्वा गाढबन्धने बद्ध्वा केशेषु तवा कृष्या रज्जुवीतामताडय हरिश्चन्द्रमथो वाचा वाचा परुषया तदा श्रीतात् वध्यतामेषा दुष्टात्मा विचारय तद्वाक्यम् भूपते श्रुत्वा वज्रपातोपमम् तदा पीपमानोत चाण्डालम् प्रास्ते वद सङ्कितः न शक्तोऽहमिदम् कर्तुम् प्रेष्यम् देहि ममापरम् असाध्यामपि यत्कर्म तत्करिष्ये त्वयोदितम् श्रुत्वा तदुक्तम् वचनम् स्वपचो वाक्यमब्रवी मा भेषे त्वम् गृहाणासि वदोष्या पुण्यदो मतः बालानामेव भयदा मेयम् रक्षा कदाचन तच्छ्रुत्वा वचनम् तस्य राजा वचनमब्रवीत् स्त्रियो रक्षा प्रयत्नेन न हन्ताव्या कदाचन शिवदे कीर्तितम् पापम् मुनिभिः धर्म तत्परे पुरुषो या स्त्रियम् हन्यात् ज्ञानतो ज्ञानतोऽपि वा नरके पच्यते सोऽथा महारौरवपूर्वके नरके पच्यते सोऽथा महारौरवपूर्वके
नित्यान्दाल उवाच मांगदांसि गृहाणेनं तीक्ष्णं व्यद्युत समप्रभं यत्रेकस्मिन् वदं नीते बहूनां तु सुखं भवेत् तस्य हिंसा कृता नूनं बहु पुण्यप्रदा भवेत् भक्षितान्यनया भूरि लोके डिम्भानि दुष्टया भक्षितान्यनया भूरि लोके डिम्भानि दुष्टया तच्छिप्रं वद्यतामेष लोका स्वस्थो भविष्यति श्रीराजा उवाच चाण्डालाधिपते तीव्रं व्रतं श्रीवदवर्जनम् आजन्मस्ततो यत्नं न कुर्यन्ति वदे तव श्रीचाण्डाल उवाच स्वामि कार्यं विना दुष्ट किं कार्यं विद्यते परं गृहीत्वा वेतनं नीत्य कस्मात् कार्यं विलुम्पसि या स्वामी वेतनं गृह्य स्वामी कार्यं विलुम्पते नरकान्निस्थिति तस्य नास्ति कल्पायुतेरपि श्रीराजा उवाच चाण्डालनाथ मे देहि प्राप्यमन्यत्सु दारुणं स्वशत्रुं ब्रूहितं क्षिप्रं घातयिष्यामि संशयं घातयित्वा तु तं शत्रुं तव दास्यामि मेदनीं देवदेवो रगे सिद्धै गन्धर्वैरपि संयुतं देवेन्द्रमपि जेष्यामि निहत्यानि सितेसरे एतत् श्रुत्वा ततो वाक्यं हरिश्चन्द्रश्च भूपते चाण्डालाकुपते प्राह वेपमानं महीपतिं नेतद्वाक्यं सुघटितं यद वाक्यं दास्कीर्तितं श्रीचाण्डाल उवाच चाण्डाल दासतां कृत्वा सुराणां भाससे वचः दास किं बहुना नूनं शृणु मे गदतो वचः निर्लज्ज तव चेदस्ति किञ्चित् पापभयं हृदि किमर्थं दासतां यात चाण्डालस्य तु वेश्मनि गृहाणेनं तथा खड्गम् अस्या छिन्दि शिरोम्भुजम् एवमुक्त्वा त चाण्डालो राज्ञे खड्गं न्यवेदयत् ॐ श्रीमद्देवे भागवते महापुराणे अष्टादश सहस्र्यां संहितायां सप्तमस्कन्धे श्रीचाण्डाल अज्ञया श्रीहरिश्चन्द्रस्य खड्गग्रहण वर्णनं नाम पञ्चविंशोऽध्यायः सम्पूर्णम्।